शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय शङ्कराय च मजस्कराय मजस्कराय च शङ्कराय शङ्कराय च मजस्कराय शङ्करायेति शङ्कराय च मजस्कराय मजस्कराय च मजस्कराय च मजस्कराय च मजस्कराय च मजस्कराय मजस्कराय च नमो नमश्च मजस्कराय मजस्कराय च नमः मजस्करायेति मजः कराय च नमो नमश्च च नमः शिवाय शिवाय नमश्च च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय च शिवतराय च शिवाय शिवाय च शिवतराय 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 च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय च नमो नमश्च च नमः जमे मे जमे गुप्तं गुप्तं मे जमे गुप्तं मे गुप्तं गुप्तं मे गुप्तं गुप्तं मे गुप्तं च गुप्तं च गुप्तं गुप्तं च मे गुप्तं गुप्तं च मे जमे गुप्तिः गुप्तं मे जमे गुप्तिः मे गुप्तिः गुप्तं मे गुप्तिश्च गुप्तं मे गुप्तिश्च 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 मे गुप्तिश्च मे जमे मतिर् मतिर् मे जमे मतिः मे मतिर् मे मतिश्च मतिर् मे मतिश्च मतिश्च मतिर् मतिश्च मे च मतिर् मतिश्च मे जमे जमे सुमतिः सुमतिर् मे जमे सुमतिः मे सुमतिः सुमतिर् मे सुमतिश्च सुमतिर् मे सुमतिश्च सुमतिश्च सुमतिः सुमतिश्च मे च सुमतिः सुमतिश्च मे सुमतिरिति सुमतिः च मे च मे मतिः मे एष वै दीर्घो नाम यज्ञः यज्ञो वै तत्र मनुष्या भवन्ति यद्वैतेन यज्ञेन यजन्ते तेन वै कृतो नाम यज्ञः कल्पते वै तत्र प्रजाभ्यो योगक्षेमः यद्वैतेन यज्ञेन यजन्ते विनिवेत्वा वयस्पति देवानाम् धेनुगुम् सुदुघामनपस्फुरन्ति इन्द्रः सोमम् पिबतु क्षेमो अस्तु नः